ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र सन्धिप्रकरणे भवामः। सन्धिप्रकरणेपि अच्सन्धिप्रकरणं प्रचलति। तस्य प्रकरणस्य 47 पाठः गतपाठः अस्माभिः पठितः। तस्मिन् पाठे अस्माभिः तत्र अकः सवर्णे दीर्घः इति सूत्रं पठितं। सूत्रमादाय विचारः कृतः। तत्रापि विशिष्य सूत्रे अचि इति पदं यत् पदम् अनुवृत्तितया स्वीक्रियते इको यणचि इत्यतः इको यणचि तस्य अचि इति पदम् अनुवर्तनं पदस्य अनुवर्तनम् एतत् सूत्रं प्रति यद्भवति तत् कुतः तत्र कुमारीशेते इत्यादिषु सवर्णदीर्घः यथा न स्यात् तत्र अस्माभिः विमर्शः कश्चन कृतः। तर्हि पूर्वोत्तरपक्षाभ्यां तत्र अचि इति अनुवर्त्यमानस्य पदस्य तत्र चारितार्थ्यम् अस्माभिः विचारितं। तत्र पूर्वपक्षः उपस्थापितः यत् ग्रहणकशास्त्रबलादेव तत्र दीर्घः यः ईकारः तस्य नाज्झलौ इति निषेधप्रवृत्तौ प्रवृत्तिः नाम इति निषेधप्रवृत्तौ तस्य ग्रहणं भविष्यति। अतः नाज्झलौ इत्यनेन एव कुमारीशेते इत्यत्र तत्र सवर्णदीर्घः न भविष्यति, सावर्ण्यस्य एव अभावात्। परन्तु तत्र उक्तं यद्भोः नाज्झलौ इति निषेधप्रवृत्तिसमये तु तत्र ग्रहणकशास्त्रस्य लब्धात्मकत्वमेव न भवति। नाम तावता ग्रहणकशास्त्रस्य बोधः न जातः भवति। तल्लब्धात्मकम् अष्टाध्यायिक्रमानुसारं तस्य उपलब्धिरेव न भवति, निष्पत्तिरेव न भवति इति कृत्वा दीर्घस्य ईकारस्य शकारस्य च मिथः तुल्यास्य प्रतनम् इत्यनेन सवर्णसंज्ञा भवत्येव। तद्वारणाय प्रकृते अचि इत्यस्य अनुवर्तनं स्वीकर्तव्यं। तेन ईकारशकारयोः मध्ये सावर्ण्ये सत्यपि शकारः अच् नास्ति इति कृत्वा तत्र सवर्णदीर्घो न भवति इति कश्चन सिद्धान्तः पूर्वोत्तरपक्षोपस्थापनपूर्वकः अस्माभिः ज्ञातः। ततः सूत्रकारस्य तत्र स्वकीयं मतमपि दृष्टं यत् अकोकिदीर्घः इत्येव सुवचं, नाम एवमेव तत्र उदाहरणं भवतु इति। तत्र एकं प्रत्युदाहरणं त्यक्तम् अभूत् इति अहं चिन्तयामि गतपाठे। तद् अधुना श्रोतुं शक्नुमः। अकः किं हरये इत्युक्तं खलु मूले। तस्य व्याख्यात्रा चर्चा न कृता, अतः अस्माभिः कर्तुं शक्यते। अकः किं नाम अकः परः एव भवेत् तस्य सवर्णः अच्, तदा एव, अन्यथा न। हरे ए चतुर्थी विभक्तिः अस्ति। हरये तत्र मूलशब्दः स्थितिः का भवति? हरि ङि हरि ङे ङे इत्यस्य ए अवशिष्यते। घेर्ङिति इत्यनेन घिसंज्ञकस्य हरि इत्यस्य इकारस्य स्थाने ए इति गुणः भवति। हरे ए इति वयं पठिष्यामः अग्रे। हरये इत्यस्य रूपसिद्धिं शब्दाधिकारप्रकरणे द्रक्ष्यामः। अतः हरे ए इत्यवस्थायां हरे इत्यत्र यः ए तस्य स्थाने अयादेशः भवति हरय ए इति। यदि अकः सवर्णे दीर्घः इति नोच्येत, सवर्णे दीर्घः इत्येव यदि उच्येत, तर्हि यस्य कस्यापि वर्णस्य यः कोऽपि सवर्णः वर्णः परतः यदा भविष्यति तत्र सर्वत्रापि दीर्घ एकादेशः एव भविष्यति। सा च अनिष्टता। यथा हरे ए इत्यत्र रेफात् परतः यः विद्यते ए इति वर्णः सः अकप्रत्याहारे नान्तर्भवति। ततः सूत्रे ए इति नोक्तं चेदपि अत्र ए हरे नाम हरे इत्यत्र विद्यमानः ए ङे इत्यस्य च ए अनयोः सवर्णत्वम् अस्ति खलु। अतः उभयोः अपि तत्र सवर्णदीर्घे सति हरै ए अनयोः
तत्र दीर्घः ऐ इति वर्णः स्यात्, हरै इति अनिष्टः प्रयोगः स्यात्, स तु न भवतु, एतदर्थं तत्र अकः इत्युच्यते। समीचीनम् इति प्रत्युदाहरणं। ततः परम् अस्माभिः तदेव ग्रन्थकारेण स्वकीयं मतं तत्र उपस्थापितम्। अकोकिदीर्घः इत्येव सुवचं, नाम एतावदेव सूत्रं यदि क्रियते चेत् पर्याप्तम् इति। नाम सर्वं बहु तत्र गौरवभूतं व्याख्यानं कर्तव्यम् इत्यपि न भविष्यति, सर्वापि मर्यादा संरक्षिता सुरक्षिता च भविष्यति इत्युक्तम्। समीचीनम् इति तत्र एतावान् विशेषः अस्माभिः गते पाठे दृष्टः। इदानीं वयं दीर्घस्य एव प्रसङ्गे अग्रे कञ्चन विकल्पं काञ्चिच्च विशिष्टां व्यवस्थां द्रक्ष्यामः। समीचीनं। तदर्थम् अग्रे किञ्चन वार्तिकं पठिष्यते। एवञ्च अत्सन्धिप्रकरणस्य 48 पाठः एषः भवत्यारब्धः। समीचीनम्। आम्, तर्हि तत्र वार्तिकम् अस्ति। ऋतिसवर्णे रुवा इति व्याख्याता कथं प्रवेशयति एतं विषयं प्रति तत् पश्यन्तु। ऋतिरुवा इति वार्तिकं, नाम भाष्ये एवम् इदं वार्तिकं दृश्यते। ऋतिरुवा इति वार्तिकम् अकः सवर्णे इत्यतः अनुवृत्तसवर्णपदेन योजयित्वा पठति। नाम एतद्वार्तिकं प्रति अकः सवर्णे दीर्घः इत्यस्मात् सूत्रात् सवर्णे इति अनुवर्तते, अतः तद् अनुवृत्तं यत्पदं तद् योजयित्वा दीक्षितवर्यः अत्र एतद्वार्तिकं पठन् अस्ति। ऋतिसवर्णे ऋवा इति। समीचीनम्। किं पठति? ऋतिसवर्णे ऋवा। वार्तिकस्य पदपरिचयं पश्यामः। ऋति इति ऋत् इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते। समीचीनं। सवर्णे इति तस्य विशेषणं सप्तम्यन्तम्। अग्रिमं पदं ऋ इति लुप्तप्रथमाकं, नाम अत्र प्रथमा लुप्ता वर्तते, स्पष्टतार्थं तत्र ऋ एवं रीत्या अविभक्तिकः निर्देशः एषः क्रियते। ततः वा इति अव्ययपदं भवति। समीचीनं। तत्र कथ्यते अक इत्यनुवर्तते। अग्रे कथयन् अस्ति, नाम अकः सवर्णे दीर्घः इत्यस्मात् अकः इति अनुवर्तते। एकः पूर्वपरयोः इति च सः अधिकारः अपि अत्र आयाति। समीचीनं। मूले तावत् साक्षात् उदाहरणमेव दत्तं, पक्षे विपक्षे च, नाम उभय पाक्षिकम् अपि उदाहरणं तत्र, नाम उदाहरणद्वयमपि मूले प्रदत्तं। परन्तु वार्तिकस्य अर्थः कः तत् पश्यन्तु। व्याख्यात्रा उच्यमानः वर्तते। अर्थः किं कथयति? अकः सवर्णे ऋतिपरे, नाम अकः इति पञ्चमी खलु यत्पदम् अनुवृत्तं वर्तते गतसूत्रात्। तस्मात् सवर्णे ऋतिपरे, नाम अकप्रत्याहारस्थात् वर्णात् यदि तस्मिन् अकप्रत्याहारे यदि तस्य सवर्णः ऋत् नाम ऋवर्णः यदि परतः वर्तते, तर्हि ऋवर्णः कस्य सवर्णी भवितुमर्हति इति चेत् ऋवर्णस्य एव सवर्णी भवितुमर्हति। तर्हि स्पष्टं यत् पूर्वम् अक्त्वेन ऋवर्णः एव भविष्यति, परतः तस्य सवर्णी ऋवर्णः अत एव लप्स्यते। समीचीनम्। अतः अकः सवर्णे ऋतिपरे पूर्वपरयोः ऋ इत्येकादेशः स्यात् इत्यर्थः। नाम अयम् एकादेशः भवति, विकल्पेन भवति इति तदपि योजनीयं, यतः सूत्रे वार्तिके ऋतिसवर्णे ऋवा इति पठितम् अस्ति। अतः समीचीनम्। अग्रे कथयति होतृकार इति। नाम रूपं मूले पश्यन्तु, रूपद्वयं साधनीयम् अस्ति अस्माभिः। होतृकारः इति होतृकारः इति।
होतुः ऋकारः इति स्थितौ तदेव कथयन्नस्ति अग्रे होतृ ऋकार इति स्थिते नाम तत्र समासः एवं वक्तव्यः होतुः ऋकारः इति समासानन्तरं या स्थितिः उपलभ्यते सा एव स्थितिः अत्र व्याख्यात्रा उपस्थापिता वर्तते तावदेव कथयति होतृ ऋकार इति स्थिते अनेन द्वयोः ऋकारयोः अनेन केन नाम ऋतिसवर्णे ऋवा इति यद्वार्तिकं तेन वार्तिकेन द्वयोः ऋकारयोः नाम द्वयोः ऋवर्णयोः स्थाने ऋकारविलक्षणः नाम ऋ इत्येव कश्चन विलक्षणः नृसिंहवत् द्यन्तरात्मा ऋकारो रेफद्वयवान् कश्चिद्वर्णो भवति इति पश्यन्तु पङ्क्तेः आशयम् अवगच्छन्तु नाम अत्र पङ्क्तेः आशयस्य बोधनादपि पूर्वम् अथवा कथनादपि पूर्वम् अहं भवतां कृते अत्र किं वक्तुम् इच्छामि अनयोः द्वयोः स्थाने यः ऋ इति वर्णः यः ऋ इति आदेशः क्रियते खलु सः ऋ इति आदेशः कश्चन विशिष्टादेशः वर्तते अतः तत्र किञ्चित् अस्माभिः अवधानं कर्तव्यं वर्तते समीचीनं किं कथयति होतृ ऋकार इति स्थिते अनयोः द्वयोः ऋकारयोः नाम पूर्वं यः ऋवर्णः वर्तते परतः च यः ऋवर्णः वर्तते तयोः स्थाने ऋकारविलक्षणः नाम विलक्षणः कश्चन ऋकारः नृसिंहवत् नाम नृसिंहाकृतिवत् द्यन्तरात्मा इति नाम तत्र द्वयोः कयोः चित् मध्ये भवति एषः ऋकारः कीदृशः रेफद्वयवान् नाम अत्र रेफद्वयं भवति कश्चिद् वर्णः भवति कश्चन वर्णः तत्र भवति इत्यर्थः तर्हि तस्य वर्णस्य आकृतिः अत्र शब्दैः एतेन ग्रन्थकारेण उक्ता वर्तते यदि साक्षात् सा आकृतिः द्रष्टव्या तर्हि यद्यपि मम सविधे अत्र पुरतः अङ्कनी अहं भवतां कृते दर्शयितुं यदि शक्नोमि स्म तर्हि विलिख्य अपि दर्शयितुं शक्यते स्म परन्तु चिन्ता नास्ति भवन्तः श्रुत्वापि अस्य आकृतिम् अत्र अवगन्तुं शक्नुवन्ति एव समीचीनं तत्र किमुच्यते भवन्तः यदि टीकान्तरं किमपि पश्यन्ति पुस्तकान्तरे कदाचित् स्यात् गोपालदत्तपाण्डेवर्येण हिन्दीटीकायां वा अथवा अन्यस्यां टीकायाम् अस्य आकृतिं भवन्तः द्रष्टुं शक्नुवन्ति सा एव आकृतिः एतेन अत्र उक्ता वर्तते तावदेव समीचीनं नाम तत्र किम् उक्तवान् तत् पश्यन्तु भवन्तः रेफद्वयवान् कश्चित् वर्णः भवति इति नाम अत्र नृसिंहवत् तस्य आकृतिः भवति अपि च रेफद्वयं तत्र भवति इत्यर्थः ऋकारे वस्तुतः रेफांशः पूर्वमेव भवति तर्हि एतस्य आकृतिः कथम् अवगन्तव्या इति चेत् भवन्तः आदौ किं कुर्वन्तु स्वटिप्पणीपुस्तिकायां रेफं लिखन्तु समीचीनं रेफः लिखितः इदानीं किं कुर्वन्तु उपरि शिरोरेखां स्थापयन्तु उपरि वर्णेषु अस्माभिः उपरि रेफः लिख्यते खलु अर्धचन्द्रवत् किञ्चित् उपरि रौण्ड् कृत्वा तम् उपरि योजयन्तु नाम यदा रेफस्य ऊर्ध्वगतिः भवति तदा का स्थितिः भवति तादृशीं स्थितिं तादृशीम् आकृतिम् उपरि लिखन्तु अस्य एव रेफस्य यः अधः रेफः अस्ति यः समग्रतया लिखितः भवति तस्य पादे ऋवर्णं योजयन्तु एषा आकृतिः अर्थात् एते वर्णाः अस्मिन् ऋवर्णे भवन्ति कस्मिन् ऋवर्णे यः ऋवर्णः अत्र ऋतिसवर्णे ऋवा इत्यनेन द्वयोः ऋवर्णयोः स्थाने विधीयते वस्तुतः सः द्रष्टुं ह्रस्व ऋवत् प्रतीयते अथवा श्रूयते परन्तु तथा न तत्र तस्य आकृतौ कश्चन भेदः तत्र भाष्यादिषु प्रतिपादितः वर्तते नाम नृसिंहाकृतिः यथा भवति तद्वद् अस्य आकृतेः कल्पना काचित् क्रियते नृसिंहः यथा
तत्र शिरसः ऊर्ध्वं तु सिंहः भवति, ततः अधः तु सः नरः भवति इति यथा कल्पना क्रियते, तद्वद् अत्रापि अस्य उपरि तु किञ्चित् व्यञ्जनत्वं दृश्यते, अधः स्वरत्वम् इव दृश्यते। एवं रीत्या व्यञ्जनभूतं यद् रेफद्वयं वर्तते तेन सह मिश्रितः यः ऋ इति स्वरांशः यः भवति सः अस्मिन् विलक्षणे ऋवर्णे भवति इति अत्र उच्यमानं वर्तते। नाम एषः अत्र अस्य आकृतिः स्पष्टतया एवं भवति, यद्यपि सन्धिकरणसमये तु तस्य सामान्यतया एव लेखनं भवति, यथा होतृकारः अथवा एकः ऋवर्णः यथा दृश्यते तद्वदेव तस्य दर्शनं वर्तते। परन्तु अस्य आन्तरिकं विभागं यदि कुर्मः तर्हि अत्र विशेषः कश्चन वर्णः एतादृशः भवति, रेफद्वयवान् अत्र ऋकारः ऋवर्णः कश्चन भवति इति तत्र प्रतिपाद्यते शिक्षादिषु अपि च भाष्यादिषु अपि। अतः एषः ऋवर्णः नृसिंहाकृतिरिवर्णः इति नाम्ना अपि प्रसिद्धः भवति। यद्यपि लेखने सन्धिवेलायां लेखने तत्र भेदविशेषः नास्ति, परन्तु यदा वयं सूक्ष्मतया पश्यामः कियान् अंशः अत्र स्वरांशः वर्तते, कियान् अंशः अत्र रेफांशः वर्तते, तदा स्पष्टतार्थं किञ्चित् विलिख्य अपि अस्माभिः अस्य दर्शनं कर्तुं शक्यते, यश्च प्रकारः मया भवतां कृते अधुना सूचितः। अतः प्रथमः यः अत्र प्रयोगः अथवा प्रथमं यद् रूपं होतृकारः, यच्च होतृ ऋकारः इति स्थिते द्वयोः ऋवर्णयोः स्थाने ऋवर्णः यः विहितः सः ऋकार विलक्षणः कश्चन नृसिंहाकृतिमान् कश्चन द्व्यन्तरात्मा। नाम तत्र द्वौ तस्य आत्मनि रेफौ वर्तेते भवतः, तस्य अन्तः भवति रेफद्वयम् इति, रेफद्वयवान् सः विलक्षणः कश्चन वर्णः भवति इति अस्माभिः अस्य विशिष्टस्य वर्णस्य विषये तत्र बुद्धौ अयं विषयः अयं सिद्धान्तः भवति स्थापनीयः। समीचीनं। ततः एतद् अग्रे कथयति, एतदभावे रूपं दर्शयति। नाम एषः विलक्षणः वर्णः यस्मिन् पक्षे न भवति, यतः विकल्पेन खलु अयं ऋवर्णः ऋत्सवर्णे ऋवा इत्यनेन विहितः, तर्हि यस्मिन् पक्षे न भवति तस्मिन् पक्षे रूपं दर्शयति। कथं तद्रूपं वर्तते तत् पश्यन्तु। किं कथयति, तद् रूपं वर्तते होतृकारः, तत्र अकः सवर्णे दीर्घः इत्यनेन दीर्घः भवत्येव। नाम नृसिंहाकृतिमान् यः वर्तते अयं ऋवर्णः सः पाक्षिकः, नाम एकस्मिन् एव पक्षे भवति, अपरत्र तु सवर्णदीर्घः भवत्येव। अतः होतृकारः इत्यपि प्रयोगः भवति। नृसिंहाकृतिमान् रेफद्वयवान् ऋकारः कश्चित् विशिष्टः वर्णः यः सः अपि अत्र द्वयोः ऋवर्णयोः स्थाने भवति इत्युच्यते। समीचीनम्। इदानीम् एकं वार्तिकम् इदं पठितम्। एतादृशम् एव वार्तिकम् अन्यदपि वर्तते। एकस्य वर्णस्य एव भेदः, अन्यानि कार्याणि सर्वाणि अपि तत्र समानानि यथा अधुना अस्माभिः ज्ञातानि। तत्र वार्तिकमस्ति लुतिसवर्णे लुवा इति। लुतिसवर्णे लुवा इति इत्यत्र पदच्छेदं पश्यामः यदि पूर्ववदेव लुत् इति तपरकरणम् अस्ति, तस्य सप्तमीविभक्तेः एकवचने लुति सवर्णे, सवर्णे इति तस्य विशेषणं भवति। पदद्वयमपि सप्तम्यां विभक्तौ वर्तते, अतः तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा अत्र उपतिष्ठते। लुतिसवर्णे लुवा, लु इति लुप्तप्रथमाकं पदं, वा इति अव्ययपदं भवति। समीचीनं। वार्तिकस्य अर्थं कथयति व्याख्याता। किं कथयति तत् पश्यन्तु। अकः सवर्णे लुति परे, एवं खलु, नाम अकप्रत्याहारस्थः यः वर्णः
तस्मात् वर्णात् तस्य वर्णस्य सवर्णी यदा परतः भवति कः ल तर्हि पूर्वपदस्य अन्ते ल इत्येव वर्णः भविष्यति परपदस्य आदिः वर्णः अपि अत्र ल इत्येव वर्णः भविष्यति इति स्फुटं समीचीनम् अतः किं कथयति होतृ लकार न वार्तिकस्य अर्थः कः उक्तः अकः सवर्णे लिति परे पूर्वपरयोः ल इति एकादेशः वा स्यात् इत्यर्थः नाम विकल्पेन एकादेशः भवति आम् अत्र पूर्वपदस्य अन्ते ऋवर्णः भविष्यति समीचीनं लवर्णः अपि भवितुम् अर्हति ऋवर्णः अपि भवितुम् अर्हति कुतः यथा उभयोः सावर्ण्यम् अस्ति अतः तादृशम् उदाहरणं कदाचित् दुर्लभं स्यात् यस्य पदस्य अन्ते लवर्णः स्यात् कश्चन धातुः गृहीतुं शक्यते यथा गम्ल इति धातुः वर्तते गम्ल लकारः नाम गम्ल इति धातोः लकारः इति परन्तु अत्र तु उदाहरणं होत्लकारः इत्येव प्रदत्तं वर्तते समीचीनं तत्र यतः ऋलुवर्णयोः मितः सावर्ण्यं भवत्येव इति वयं जानीमः इति कृत्वा अत्र पूर्वपदस्य अन्ते ऋवर्णः अपि भवितुम् अर्हति नास्ति तत्र क्लेशः परतः तु लवर्णः एव अपेक्षितः समीचीनं तर्हि उदाहरणं साधनीयमस्ति अस्माभिः होत्लकारः इति तत्र कथयति होतृ लुकार इति स्थिते ऋकारस्य लुकारस्य च स्थाने नाम ऋवर्णः यः वर्तते लुवर्णः च यः वर्तते तद्वर्णद्वयस्य स्थाने नृसिंहवत् जन्तरात्मा लुकारः द्विलकारवान् कश्चिद् वर्णो भवति इति तद्वदेव नाम तत्र गत उदाहरणे यथा आकृतिलेखनसमये मया भवतां कृते उक्तं नाम एवं रीत्या रेफं लिखन्तु उपरि एकम् ऊर्ध्वं रेफं योजयन्तु अधः तत्र स्वरांशं योजयन्तु तद्वत् अत्रापि अस्य आकृतिः कथम् अवगन्तव्या नाम व्यञ्जनरूपं लवर्णः तदनन्तरं व्यञ्जनरूपं लवर्णः अपरः तृतीयः अत्र स्वरांशः यः भवति सः भवति लवर्णस्य ल इति व्यञ्जनम् एकम् अपरं ल इति व्यञ्जनं तृतीयः स्वरांशः अत्र ल इति स्वरस्य भवति इति अतः लकारद्वयवान् कथयति किं कथयति पश्यन्तु नाम होतृ लकार इति स्थिते ऋकारस्य लकारस्य च स्थाने नृसिंहवत् नाम नृसिंहाकृतिवत् द्व्यन्तरात्मा एवं खलु नाम यस्य अन्तरात्मनि तत्र द्वौ व्यञ्जनरूपौ लकारौ भवतः तादृशः स्वरविशेषः लकारः द्विलकारवान् नाम द्विलकारवान् सः भवति कश्चिद् वर्णः भवति कश्चिद् विशिष्टः वर्णः तत्र जायते भवति इत्यर्थः अतः एषः विशिष्टः स्वरः वर्तते यद्यपि तत्र ऋ इति वर्णे रेफांशः कश्चन भवति ल इति स्वरे अपि लकारांशः कश्चन भवति परन्तु सति रेफांशे अपि सति लकारांशे अपि अनयोः स्वरयोः नाम ऋ लु अनयोः स्वरयोः व्यञ्जनत्वं न भवति तद्वद् अस्यापि उभयोः ऋ लु इत्यनयोः स्थाने यः लु वर्णः क्रियमाणः वर्तते अथवा उभयोः ऋ ऋ अनयोः स्थाने ऋ इति गते उदाहरणे यथा दृष्टं ऋ इति वर्णः क्रियमाणः वर्तते अस्यापि विलक्षणस्य रेफद्वयवतः ऋवर्णस्य अथवा विलक्षणस्य लकारद्वयवतः लवर्णस्य व्यञ्जनत्वं नास्ति अस्ति स्वरत्वमेव परन्तु एतौ द्वौ विशिष्टौ स्वरौ शुद्धः ऋवर्णः शुद्धः लवर्णः अथवा अयं नृसिंहाकृतिमान् ऋवर्णः अथवा नृसिंहाकृतिवान् लुवर्णः अनयोः स्वरत्वमेव वर्तते समीचीनम् अतः उभयोः स्थाने कः वर्णः ल इति कश्चन विलक्षणः वर्णः भवति इति पक्षे इति एवं खलु कथयति अग्रे पक्षे ऋकारः सावर्ण्यात् पक्षे होतृ लुकारः इति उक्तं खलु
तत्र एकस्मिन् पक्षे एव अयं लृ इति आदेशः, तर्हि अपरत्र किं भविष्यति? तर्हि कथयति सावर्ण्यात् ऋ इत्येव भवति। कुतः? यतः लृ वर्णस्य तु दीर्घः नास्ति, अतः दीर्घत्वेन सवर्णदीर्घत्वेन तत्र ऋ वर्णः एव आगमिष्यति। अतः होतृ लृकारः इति दीर्घत्वेन होतृकारः इत्येव वर्णः भवति इत्यर्थः। एवं खलु कथयति तत्र व्याख्यातारं पश्यन्तु। पक्ष इति नाम पक्षे इति उक्तद्व्यन्तरात्मकवर्णाभावपक्षे नाम वर्णस्य अभावपक्षे ऋकारस्य लृकारस्य च स्थाने अकस्सवर्णे इति दीर्घः भवन् ऋलुवर्णयोः इति सावर्ण्यात् ऋकार एव भवति लृकारस्य दीर्घाभावादिति भावः। लृवर्णस्य दीर्घः भेदः तु नास्ति, अतः सवर्णे दीर्घे सति अत्र ऋ इत्येव वर्णः भवति। अतः होतृ लृकारः इत्यत्र दीर्घपक्षे होतृकारः इत्येव प्रयोगो भवति इत्यर्थः। समीचीनम् इति विशिष्टा काचित् एषा व्यवस्था वर्तते। अग्रे कथयति अतएव होतृ लृकार इत्यत्र सवर्णदीर्घपक्षे होतृकार इत्येवोदाहृतं भाष्ये नाम भाष्ये अपि अतः एव नाम सवर्णदीर्घत्वं न भवति इति कृत्वा भाष्ये अपि होतृकार इत्येव उदाहृतं वर्तते इत्येव उदाहरणं प्रदर्शितं वर्तते भाष्यकारेण। समीचीनम्। अग्रे कथयति अथ ऋतिरुवा लुतिलुवा इत्यत्र विधेयवर्णस्वरूपम् अथवा विधेयं वर्णरूपम् एवं पाठभेदः अपि अस्ति अत्र इत्यत्र विधेयवर्णस्वरूपं विविनक्ति नाम विवेचनं करोति नाम ऋतिरुवा एतेन उभयोः ऋकारयोः स्थाने ऋ इति वर्णः पठितः खलु अपि च लुतिलुवा उभयोः ऋ लृ अनयोः स्थाने लृ इति विलक्षणः कश्चन वर्णः पठितः तयोः स्वरूपं यथा अस्माभिः अधुना व्याख्यात्रा पूर्वं तस्य स्वरूपम् उक्तमेव खलु नृसिंहवत् द्व्यन्तरात्मा ऋकारो रेफद्वयवान् कश्चित् वर्णो भवति इति उक्तं खलु। अतः तयोः विषये अग्रे नाम तयोः स्वरूपं मूले इतोपि स्पष्टतया स्वयं विविनक्ति कः ग्रन्थकारः कथं किं कथयति व्याख्याता ऋतिरुवा लुतिलुवा इत्युभयत्रापि विधेयं वर्णद्वयं द्विमात्रमिति। पश्यन्तु मूले पश्यन्तु ऋतिरुवा लुतिलुवा इति उभयत्रापि नाम वार्तिकद्वये अपि विधेयं वर्णद्वयं द्विमात्रं नाम विधेयं ययोः वर्णयोः आभ्यां वार्तिकाभ्यां विधानं क्रियमाणं वर्तते। ऋतिरुवा इत्यनेन किं विधानं क्रियमाणं वर्तते ऋ लुतिलुवा इत्यनेन वार्तिकेन किं विधानं क्रियमाणं वर्तते लृ इति विधानं खलु क्रियमाणं वर्तते। कथयति इदं वर्णद्वयं द्विमात्रं वर्तते द्रष्टुं तु भासते यत् एका एव मात्रा स्यात् यथा अस्माभिः ऋवर्णः दृश्यते लिख्यते तद्वदेव अयमपि ऋवर्णः वर्तते यथा लृवर्णः लिख्यते तद्वदेव अयं लृवर्णः अपि दृश्यमानः वर्तते एवं खलु। अतः इदं विधेयं वर्णद्वयं द्विमात्रम् अस्ति कथं यथा पूर्वमुक्तं खलु कथं द्विमात्रत्वं वर्तते तद् अत्र कथयन् अस्ति एतत् तदेव उपपादयति नाम तदेव प्रतिपादयति उत्पादयति नाम कथम् इति बोधयति किम् आद्यस्य मध्य इति उपरि पश्यन्तु आद्यस्य मध्ये द्वौ रेफौ नाम ऋतिसवर्णे ऋवा इत्यनेन ऋवर्णः यः विधीयते तस्य मध्ये द्वौ रेफौ भवतः मध्ये द्वौ रेफौ भवतः अग्रे कथयति तयोरेका मात्रा अग्रे कथयति नाम व्यञ्जनानाम् अर्धमात्रतया एकैकस्य रेफस्य अर्धमात्रत्वादिति भावः। समीचीनं नाम यः प्रथमः ऋतिसवर्णे ऋवा इत्यनेन यः ऋ इति एकादेशः उभयोः ऋवर्णयोः स्थाने विधीयते तत्र
मध्ये द्वौ रेफौ स्तः, अतः द्वयोः रेफयोः एका मात्रा इति कथयति मूले। द्वयोः एका मात्रा, अर्धं मात्रा एकस्य रेफस्य, अर्धा मात्रा एकस्य रेफस्य, अर्धा मात्रा च अपरस्य रेफस्य, आहत्य एका मात्रा खलु सम्पन्ना। अग्रे कथयति अभितः अज्भक्तेरपरा इति, एवं खलु, एवं कथयति खलु। नाम अभितः अज्भक्तेः अपरा, नाम अभितः नाम उभयतः, नाम पक्षद्वयादपि, तदेव कथयति व्याख्याता कथयति अभितः इत्यनन्तरं रेफौ इति शेषः, नाम रेफौ अभितः नाम रेफौ उभयतः। अजभक्तेः किं कथयति, अजभक्तेः अपरा इति कथयति। अजभक्तेः इति सामान्याभिप्रायम् एकवचनम् इति, नाम अत्र सामान्येन एकवचनं प्रयुक्तं वर्तते, सामान्याभिप्रायपरकं नाम सामान्येन वक्तुं कथयति। इतोपि पङ्क्तिं स्पष्टीकरोति, कां पङ्क्तिम्, अजभक्तेः अपरा मात्रा इति अध्याहार्यं तत्र, नाम रेफद्वयस्य पुरस्तात् उपरिष्टाच्च, नाम पुरतः नाम अग्रे, उपरिष्टाच्च अपि च अनन्तरम्, उपरिष्टात् नाम उपरि इति एकमर्थमपि, नाम अग्रे इत्यपि अर्थः अस्माभिः स्वीकर्तुं शक्यते। नाम यदा वयं चिन्तयन्तु रेफद्वयं मध्ये वर्तते, तस्य पुरस्तात् नाम पुरतः नाम अग्रे, अपि च उपरिष्टात् नाम अनन्तरं, नाम प्रथमतया स्वरांशः, मध्ये रेफद्वयं, तदनन्तरं पुनः ईषत् स्वरांशः, एवं खलु, एवं रीत्या अवगन्तव्यं। रेफद्वयस्य पुरस्तात् उपरिष्टाच्च विद्यमानयोः ह्रस्वऋकारांशयोः अन्या मात्रा इत्यर्थः। अजभक्तेः अस्य अयम् अर्थः वर्तते, एवं खलु। नाम तदेव अत्र स्वरांशः अपि किञ्चित् किञ्चित् रेफौ अभितः वर्तते इति अवगन्तव्यम्। अभितः नाम उभयतः, नाम मध्ये रेफद्वयं, तस्य पुरस्तात् कश्चन स्वरांशः अर्धमात्रा यावान् वर्तते, उपरिष्टात् नाम रेफयोः अनन्तरं कश्चन स्वरांशः तत्र वर्तते। यद्यपि स्वरस्य एका एव मात्रा वर्तते, तां मात्रामपि डिवैड् कृत्वा नाम विभज्य अजभक्तेः इत्युक्तं, नाम भक्तिः वर्तते तत्र, नाम विभागः वर्तते स्वरांशस्यापि। यद्यपि स्वरः एकः एव तत्र ह्रस्वकालिकः एव, परन्तु तस्य अर्थः अंशः रेफाभ्यां पूर्वम्, अर्थः अंशः रेफाभ्यां परतः वर्तते इति कथयति। नाम पुरस्तात् उपरिष्टाच्च तत्र एकः स्वरांशः, अर्थात् इतोपि यदि सरलतया कथयामि, अत्र द्वौ रेफौ यौ स्तः, तौ उभयतः एकस्य एव स्वरस्य अर्थः भागः वर्तते इति तत्र बुद्धौ अस्माभिः स्थापनीयम्। एतादृशी विलक्षणा आकृतिः अस्य ऋवर्णस्य वर्तते, यः अत्र व्याख्याता तत्र नृसिंहाकृतिवत् व्याख्यायमानः वर्तते। द्रष्टुं सः सामान्य ऋवदेव भासते, परन्तु तस्य इतोपि अन्तः एतं वर्णम् उद्घाट्य यदि पश्यामः, तर्हि तस्य वास्तविकं स्वरूपम् एवं रीत्या भाष्यादिषु वर्णितं वर्तते इति कथयति तत्र ग्रन्थकारः। समीचीनं मन्ये इदानीम् इतोपि अस्य स्वरूपं भवतां स्पष्टं जातं स्यात्। अग्रे कथयति द्वितीयस्य मूले उक्तं पश्यन्तु। द्वितीयः कः? लृति सवर्णे लृ इति यः विशिष्टः विलक्षणवर्णः यः निर्दिष्टः, तस्य तु मध्ये द्वौ रेफौ नैव मध्ये द्वौ लकारौ, समीचीनं, शेषं प्राग्वत्, नाम कथयति अग्रे स्पष्टीकरोति। नाम लकारयोः एका मात्रा, नाम मध्ये लकारद्वयं भवति, व्यञ्जनांशं भवति, लकारस्य अर्धमात्रा अपरस्य लकारस्य च अर्धमात्रा आहत्य एका मात्रा। कथयति तौ अभितः विद्यमानयोः लुकारांशयोः अन्या मात्रा, लुकारांशयोः सत्यं लुवर्णः यः वर्तते ह्रस्वरूपः, तस्य कश्चन अंशः
अनयोः एतौ लकारौ अभितः नाम अनयोः लकारयोः पुरस्तात् उपरिष्टात् अर्थात् अनन्तरं च वर्तते। समीचीनम्। उपरिष्टात् इत्यस्य साक्षात् ऊर्ध्वम् इत्येव अर्थः न भवति, परन्तु अग्रे अनन्तरम् इत्यपि उपरिष्टात् इत्यस्य अर्थः भवति। समीचीनम्। अतः तत्र एवं रीत्या अत्रापि तद्वद्देव भवन्तः अवगच्छन्तु यथा ऋ वर्णविषये भवन्तः अवगतवन्तः। अतः एतादृशौ एतौ विशिष्टौ कौचित् वर्णौ भवतः ययोः स्वरूपम् एवं रीत्या उच्यते। अपि च ग्रन्थकारेण स्वयम् इदं न उच्यमानं वर्तते। कथयति अग्रे व्याख्याता, एतच्च तुल्यास्य प्रयत्नं सवर्णम्। तुल्यास्य सूत्रे भाष्यकैयटयोः स्पष्टं नाम तत्र भाष्यकारेण कैयटेन च सम्यक् तत्र भाष्ये तु अस्ति एव, भाष्यस्य व्याख्यात्रा कैयटेनपि अयं विषयः इतोपि स्पष्टतां नीतः वर्तते। अतः इतोपि विस्तरेण ज्ञानार्थं तत्र भाष्यमपि द्रष्टुं शक्नुमः। यद्यपि सर्वम् उक्तमेव अस्मिन् विषये, परन्तु भाष्ये कथम् उक्तम् इति यदि द्रष्टव्यं तर्हि भाष्यम् उद्घाट्य द्रष्टव्यम्। अस्तु, कथयति, एतेन दीर्घे प्राप्ते ह्रस्वः ऋकारः लुकारश्च अत्र विधीयते इति प्राचीनग्रन्थः परास्तः केनचन तत्र उच्यते। एवं प्राचीनेषु ग्रन्थेषु प्रायः वृत्तिग्रन्थे स्यात्, काशिकायां स्यात् इति एव कथयामि, यतः सद्यः मया तद् द्रष्टव्यम् अस्ति। नाम प्राचीने ग्रन्थे क्वचित् किम् उक्तं तत्र, नाम एषः यः ऋवर्णः विधीयते उभयोः ऋकारयोः स्थाने विलक्षणः रेफद्वयवान्, अपि च एषः यः लुवर्णः विधीयते ऋकारस्य लुकारस्य च स्थाने लकारद्वयवान्, सः ह्रस्वः वर्तते, एकमात्राकालिकः वर्तते इति यत् कथयन्ति केचन प्राचीनाः कस्मिंश्चित् ग्रन्थे, तेषां तादृशः विचारः सः अथवा सः ग्रन्थः परास्तः भवति। यतः स्फुटतया तत्र परिगणनया अत्र मात्राद्वयं खलु ज्ञायते। आम्, द्रष्टुम् अयं वर्णः कदाचित् ह्रस्ववत् भासेत, दृश्येत, परन्तु तथा नास्ति। अत्र व्यञ्जनयोः द्वयोः व्यञ्जनयोः एका मात्रा, स्वरस्य च एका मात्रा भवति, आहत्य द्विमात्राकालिकत्वम् अस्य भवति इति तत्र सिद्धान्तः एषः भवति इत्यर्थः। समीचीनम्। इति एतावान् विशेषः अत्र वर्तते अस्मिन् विचारे अनयोः द्वयोः वार्तिकयोः। समीचीनम्। अग्रे कथयति, प्रकृतिभाव इति मूले पश्यन्तु, नैव सत्यं पाक्षिक इति आदौ उच्यते। इह उभयत्रापि ऋत्यकः इति पाक्षिकः प्रकृतिभावः वक्ष्यते, ऋतिपरे अकः प्राग्वत् इति। नाम अग्रे अस्माभिः प्रकृतिभावप्रकरणे ऋत्यकः इति सूत्रं पठिष्यते। पाक्षिकः नाम वैकल्पिकः इत्यर्थः कथयति कः व्याख्याता। नाम विकल्पेन, नाम विभाषया तेन अत्र प्रकृतिभावोऽपि भवति। नाम तत्र होतृ ऋकारः होतृ लुकारः इति प्रकृतिभावयुक्तं रूपम् अपि अग्रे वक्ष्यते। प्रकृतिभावः कथयति अग्रे, निर्विकारस्वरूपेण अवस्थानम् इत्यर्थः। प्रकृतिभाव इत्यस्य अर्थः अचिरेण एव अस्माकम् अत्सन्धिप्रकरणं समाप्तं भविष्यति। नाम अत्सन्धौ अवान्तरप्रकरणं प्रकृतिभावप्रकरणम् आरब्धं भविष्यति। तत्र प्रकृतिभावो नाम कः, यद्यपि तत्रापि वक्ष्यते, अत्रापि उच्यमानं वर्तते। नाम निर्विकारस्वरूपेण अवस्थानम् इत्यर्थः। नाम विकारराहित्यं। विकारः कः, उभयोः वर्णयोः या स्थितिः आसीत् सा स्थितिः न तिष्ठति, अन्या एव स्थितिः प्राप्ता भवति, सः विकारः। यथा गङ्गा उप इन्द्र, उप इत्यत्र अकारः, इन्द्र इत्यत्र इकारः, अनयोः द्वयोः स्थाने ए इति रूपेण विकारः जायते, विकृतिः जायते। नाम तेषां या प्रकृतिः भवति तत्र विकृतिः जायते। यत्र विकृतिः न जायेत सा स्थितिः प्रकृतिभावः इत्युच्यते।
अतः निर्विकारस्वरूपेण अवस्थानम् इत्युच्यते। इतोपि स्पष्टतार्थं कथयन् अस्ति, सन्ध्यभावः इति यावत्, नाम सन्धिकार्यस्य अभावः प्रकृतिभावः इत्युच्यते। निर्विकाररूपेण अवस्थानम्, अवस्थानं नाम स्थितिः इत्यर्थः इति अग्रे वक्ष्यते। अतः भवन्तः ऋत्यकः इति सूत्रपठनसमये तत्र अथवा अधुनैव ऋत्यकः इति सूत्रं गत्वा तत्र पादटिप्पण्यां लेखितुं शक्नुवन्ति। अस्माभिः तत्र लितिसवर्णे लुवा इति वार्तिकसमये अन्तिमा पङ्क्तिः, नाम इति वार्तिकपठनसमये मूलग्रन्थस्य अन्तिमा पङ्क्तिः या पठिता आसीत्, इहोभयत्रापि ऋत्यकः इति पाक्षिकः प्रकृतिभावः वक्ष्यते इति, अस्माभिः तत्र गत्वा पुनः एकवारं ऋत्यकः इत्यस्य सूत्रस्य सङ्गतिः कर्तव्या वर्तते। पुनः तत्र गत्वा प्रकृतिभावस्थं रूपम् अपि किं भवति तदपि रूपम् अस्माभिः ज्ञातव्यं वर्तते। समीचीनम् इति एतावान् विशेषः अत्र एतद् वार्तिकद्वयस्थः भवति। इदानीं वयं सन्ध्यन्तरं, नाम अच्सन्धिरेव परन्तु अच्सन्धौ अपि अवान्तरसन्ध्यन्तरं प्रविशामः। एतावता दीर्घप्रपञ्चं वयं समापितवन्तः। तत्र प्राधान्येन अकस्सवर्णे दीर्घः इति एकं सूत्रम्, अपि च वार्तिकद्वयं पठितम्। अन्यानि अपि सूत्राणि दीर्घसम्बन्धीनि वर्तन्ते, दीर्घविषयाणि, तानि सर्वाणि अग्रिमप्रकरणेषु पठिष्यन्ते। सद्यः सन्धिदृशा तु, सन्धेः दृष्ट्या तु एतत् सूत्रद्वयमेव अत्र अस्माभिः विचारितम् अस्तु। किं कथयति अग्रिमं सूत्रं किम् अस्ति, अपि च अग्रे इदानीं पूर्वरूपप्रकरणम् आरब्धं भवति। पूर्वरूपसन्धिः अस्माभिः इदानीम् अग्रे पठिष्यते। समीचीनं। तत्र सूत्रम् अस्ति एङ्गः पदान्तात् अति इति। सूत्रस्य पदपरिचयं प्राप्नुमः। तत्र एङः इति अस्माकं पञ्चम्याः विभक्तेः एकवचनान्तं रूपं भवति। पदान्तात् इति इत्यत्र अपि तत्र पञ्चमी विभक्तिः एव अस्ति। अति इत्यत्र तत्र सप्तमी विभक्तेः एकवचनं भवति। तपरकरणं भवति। ह्रस्व अकारः अत्र तपरः वर्तते, अतः ह्रस्वस्य अकारस्य एव अत्र ग्रहणं भविष्यति। समीचीनं। कथयति, व्याख्यातारम् अनुसरामः। अमिपूर्वः इत्यतः पूर्वः इत्यनुवर्तते, तस्मात् सूत्रात् पूर्वः इत्यस्य अनुवर्तनं भवति। एकः पूर्वपरयोः इति अधिकारस्तु आयाति एव, अतः कथयति एकः पूर्वपरयोः इत्यधिकृतं। समीचीनं। तदाह पदान्तादित्यादिना सूत्रार्थं पश्यन्तु। किं कथयति, पदान्तात् एङः नाम किमपि पदं वर्तते, तस्य पदस्य अन्ते एङ् यदि अस्ति, तादृशात् एङ् वर्णात् इत्यर्थः। परे पदान्तात् एङः कस्मिन् परे इति चेत् अतिपरे इत्युच्यते। नाम अकारः यदा परतः भवति तदा तादृश अकारे परे इत्यर्थः। पूर्वरूपमेकादेशः स्यात्, नाम पदस्य अन्ते एङ् प्रत्याहारस्थः वर्णः अपेक्षितः। एङ् प्रत्याहारे के वर्णाः भवन्ति इति चेत् एङ्, ए अपि च ओ, एओम् इत्यस्मिन् वर्णद्वयमेव भवति। अतः ततः परतः कः अपेक्षितः इति चेत् अत्, अर्थात् ह्रस्वः अकारः अपेक्षितः अतिपरे। पूर्वरूपमेकादेशः स्यात्, नाम पूर्वपरयोः स्थाने पूर्वस्य यद्रूपं तद्रूपं द्वयोः अपि पूर्वपरयोः स्थाने भवति इति। पररूपे एतस्य विपरीतमासीत्,
एङि पररूपम् इत्यत्र पठितं खलु, तत्र तु पूर्वपरयोः स्थाने परस्य यद्रूपं तद्भवति स्म। अत्र तु पूर्वपरयोः स्थाने पूर्वस्य यद्रूपं तद्रूपं भविष्यति। समीचीनम् इति सूत्रार्थः। कथयति अग्रे व्याख्याता, हरे अव इति स्थिते, हरे इति किञ्चन पदं वर्तते, सम्बोधने विद्यमानं पदं वर्तते। तत्र हरि इति मूलशब्दः भवति। तस्य मूलशब्दस्य तत्र पञ्चमी क्षन्तव्यः, सम्बोधने एकवचनं भवति हरे अव। तत्र अवरक्षणे इति धातोः लोट् लकारस्य मध्यमपुरुषस्य एकवचनं भवति अव, अर्थात् रक्षणं कुरु इत्यर्थः। कथयति, हरे अव इति स्थिते अयादेशं बाधित्वा, प्रकृते अयादेशः खलु प्राप्तः केन? तत्र एचो यवायावः इत्यनेन बाधित्वा पूर्वरूपम् एकारः। अत्र पूर्ववर्णः कः? हरे इत्यत्र विद्यमानः अन्त्यः ए। परवर्णः कः? अव इत्यत्र विद्यमानः आदिः अ, यश्च सूत्रानुरोधेन अपेक्षितः अपि अस्ति, यतः अति इत्युक्तम्। अतः अनयोः द्वयोः अपि स्थाने ए इत्येव भवति। अतः किं भवति? हरेव इति भवति। मूलेपि उदाहरणं दत्तं हरेव इति। समीचीनम्। आम्, भवन्तः हरे व अनयोः मध्ये एकं वर्णविशेषं पश्यन्ति मूले, सः अवग्रहः। यथा आङ्ग्लभाषया रोमनलिपौ तत्र एस् इति लिखामः खलु, तद्वत् अत्र दृश्यते। एषः अवग्रहः इत्युच्यते। अयम् अवग्रहः अत्र प्राप्तस्य पूर्वरूपं प्राप्तवान् अस्ति यः अकारः, अव इत्यस्य अकारः, तस्य अकारस्य परिचायकः एषः। यद्यपि एषः योजनीयः एव अत्र इति नियमः नास्ति, परन्तु लेखनपरिपाट्याम् एषः संस्कृते व्यवह्रियते। एकस्य अकारस्य परिचयार्थम् एकः अवग्रहः योज्यते, दीर्घस्य आकारस्य परिचयार्थम् अथवा स्पष्टतार्थं तत्र अवग्रहद्वयम् अपि योज्यते लेखनपरिपाट्यां। विशेषेण वैदिकवाङ्मये अवग्रहनियमाः भवन्ति, परन्तु लोके तु तावत् एतस्य विषये तथा नियमः नास्ति। भवन्तः अवग्रहं विना अपि हरेव इति लेखितुं शक्नुवन्ति। लिखन्ति यदि मध्ये, तर्हि स्पष्टतार्थं वयं तत्र अस्य प्रयोगं कर्तुमपि शक्नुमः। तेन ज्ञायते आम् अत्र पूर्वरूपं वर्तते इति, अथवा अ इति वर्तते इत्यर्थः। समीचीनम्। इति तु एङि एकारात् परतः पदान्तात् एकारात् अतिपरतः इदम् उदाहरणं दृष्टम् अस्माभिः। इदानीं पदान्ते विद्यमानात् ओकारात् अतिपरतः उदाहरणं पश्यामः। विष्णो व इति साधनीयं। तत्र कथयति, विष्णो अव इत्यत्र अवादेशं बाधित्वा, एवं खलु, केन? एचो यवायावः इत्यनेन अवादेशः प्राप्तः आसीत्। तमवादेशं बाधित्वा पूर्वरूपम् ओकारः, नाम विष्णो इत्यस्य यः ओ, अव इत्यस्य च यः अ, अनयोः द्वयोः स्थाने ओ इति वर्णः भवति। अतः प्रकृते विष्णो व इति रूपं भवति। अव इत्यस्य अकारपरिचायकः अत्र मध्ये अवग्रहः योज्यते लेखनपरम्परावशात्। नापि योज्यते यदि, तर्हि अपि विष्णो व इत्यपि तत्र प्रयोगः न दुष्यति। साधुरेव अयं प्रयोगः इत्यर्थः। समीचीनम्। एतावान् विशेषः अत्र एतत् सूत्रगतः वर्तते। इदानीं तत्र अतिपरतः, नाम अकारः यदा परतः भवति तदा काश्चन विशिष्टाः व्यवस्थाः उच्यमानाः वर्तन्ते ग्रन्थकारेण। यद्यपि
इतः अग्रे यान् एतद्यत् सूत्रं वयं पठिष्यामः सर्वत्र विभाषा गोः इति एतेन विकल्पेन प्रकृतिभावः वक्ष्यते। पक्षे पररूपं पक्षे पूर्वरूपम् अपि भवति, अतः तत् सूत्रम् अत्र पठ्यमानम् अस्ति। एवमेव अग्रिमं सूत्रम् अस्ति अवङ्स्फोटायनस्य, तत्रापि एवमेव इन्द्रे च इत्यत्रापि कश्चन पूर्वरूपसम्बद्धः विशेषः वर्तते, अतः तत् सूत्रमत्र वक्ष्यते, उच्यमानं वर्तते एतत् सूत्रत्रयम्। एतत् सूत्रत्रयानन्तरं शुद्धः प्रकृतिभावः अग्रे विचारयिष्यते। भवतु। सूत्रम् अग्रिमम् एवं भवति। सर्वत्र विभाषा गोः इति। तत्र सर्वत्र इति यत् प्रथमं पदं वर्तते, तत् प्रथमं पदं अव्ययपदं भवति। एवं खलु? यतोहि तत्र त्रल् प्रत्ययः अस्य अन्ते वर्तते। त्रल् प्रत्ययः यत्र अन्ते भवति, येषां शब्दानाम् अन्ते श्रूयते, सः प्रत्ययः अव्ययभूतः भवति। एवं खलु? अतः तत्र यथा अत्र, तत्र, कुत्र, सर्वत्र इत्यादयः प्रयोगाः अस्माभिः श्रुताः स्युरेव। अतः तादृशः एव अयमपि प्रयोगः वर्तते। सर्वत्र अस्य अर्थः कः? सर्वस्मिन् इति अर्थः। यतः सप्तम्यास्त्रल् सप्तम्यन्तात् तत्र त्रल् प्रत्ययः विधीयते, अतः सप्तम्याः अर्थः तत्र भवति इति अस्माभिः तत्र बुद्धौ स्थापनीयम्। समीचीनं भवतु। इदानीं द्वितीयं पदं वर्तते विभाषा। प्रथमं पदं सर्वत्र इति अव्ययं भवति, विभाषा इति प्रथमान्तं पदं वर्तते स्त्रीलिङ्गे। गोः इति, गोः इति, गो इति शब्दस्य तत्र षष्ठीविभक्तेः एकवचनम् अस्ति। भवतु, अग्रे पश्यामः। व्याख्यातारम् अनुसरामः। किं कथयति? पदान्तादित्यनुवर्तते। एतत् सूत्रं प्रति पदान्तात् इत्यस्य अनुवर्तनं भवति गतसूत्रात्, गते पूर्वं पठितेभ्यः सूत्रेभ्यः। अग्रे कथयति प्रकृत्यान्तः पादमव्यपरे। एवं खलु? तत्र एङ्गः पदान्तात् अति इति यत् सूत्रं पठितं खलु अस्माभिः, ततः एव पदान्तात् अनुवर्तते इति तत्र बुद्धौ स्थापनीयम्। अधुनैव यत् सूत्रं पठितं, यद्यपि अष्टाध्याय्यां तद् बहु पूर्वं वर्तते, नवोत्तरशततमं तत् सूत्रम्। इदं सूत्रं तु 22-उत्तरशततमम्, अतः अष्टाध्यायिक्रमे अपि सूक्ष्मा बुद्धिः कर्तव्या। भवतु। अग्रे कथयति प्रकृत्यान्तः पादं, तत्समग्रं सूत्रम् एवं भवति। प्रकृत्यान्तः पादमव्यपरे, एवं भवति तत्समग्रं सूत्रं। तद्विषये कथयति इत्यतः प्रकृत्या इत्यनुवर्तते। किम् अनुवर्तते? प्रकृत्या इति। कथयति प्रकृत्या अर्थात् स्वभावेन। स्वभावेन अर्थात् निर्विकाररूपेण। निर्विकाररूपेण अर्थात् सन्धिकार्याभावतया, सन्धिकार्यस्य अभावावस्थारूपेण इत्यर्थः। कथयति प्रकृत्या स्वभावेन निर्विकाररूपेण। प्रकृत्या अर्थात् स्वभावेन, स्वभावेन अर्थात् निर्विकाररूपेण, निर्विकाररूपेण अर्थात् सन्धिकार्याभावेन अवतिष्ठते इत्यर्थः। तिष्ठति इत्यर्थः। कथयति यजुष्युरः इत्यतः यजुषी इति निवृत्तं। नाम इत्यतः पूर्वं सूत्रं भवति यजुष्युरः, परन्तु तस्य अत्र यजुषी इति अत्र अनुवर्तनं न भवति, तस्य निवृत्तिः भवति। तत्सूचनाय सर्वत्रेत्युपात्तम्
नाम यजुषि इति अत्र नानुवर्तते। अत्र तु सर्वत्र सर्वस्यापि प्रसङ्गस्य सर्वस्यापि स्थितेः ग्रहणं भविष्यति, यजुषि इत्यस्य तु निवृत्तिः भविष्यति इति एतद् वक्तुमेव सूत्रे सर्वत्र इति उपात्तम् अर्थात् गृहीतम् अर्थात् सूत्रे पठितम् इत्यर्थः। तेन लोके वेदे चेति लभ्यते, नाम लोके अपि वेदे अपि। पूर्वं यजुषि इति यदि आगच्छति स्म, यजुषि इति यजुःशब्दस्य सप्तम्यन्तं यदि अत्र अनुवर्तते स्म तर्हि तु तत्र यजुर्वेदे नाम वेदविशेषे एव एषा व्यवस्था भवति स्म, या व्यवस्था इदानीं वक्ष्यते अचिरेण। परन्तु वेदे वा लोके वा सर्वत्र या व्यवस्था इदानीम् उच्यमाना वर्तते सा सर्वत्रापि भवतु, एतदर्थं सर्वत्र इति पदं सूत्रे पठितम् इत्यर्थः। तदाह लोके इत्यादि प्रकृतिभाव इत्यादि मूले पश्यन्तु। लोके वेदे च नाम लौकिकप्रयोगप्रसङ्गो भवतु वैदिकप्रयोगप्रसङ्गो वा भवतु, सर्वत्रापि एङन्तस्य गोः अति, नाम एङन्तः यः वर्तते गोशब्दः, तस्य च यः एङ् प्रत्याहारस्थः वर्णः वर्तते ओ, तस्मात् अतिपरतः। इदानीं भवन्तः चिन्तयेयुः, भोः गोशब्दस्तु अस्ति एव एङन्तः, तर्हि तस्य कृते एङन्तम् इति विशेषणं कुतः? तदग्रे ज्ञास्यते। नाम एङन्तस्य गोः नाम एङन्तं यद्वर्तते गो इति शब्दस्वरूपं, तस्य यः ओ तस्मात् अतिपरे, नाम ह्रस्वः अवर्णः यदा परतः भवति तदा वा अर्थात् विकल्पेन प्रकृतिभावः स्यात् पदान्ते। नाम प्रकृतिभावः विकल्पेन स्यात्, परन्तु सः एङ् इति वर्णः पदस्य अन्ते स्यात् इत्यपि अवधेयम् इति। समीचीनं। किं कथयति अग्रे? व्याख्यातारं पश्यन्तु। प्रकृतिभाव इति स्वभावेन अवस्थानम् इत्यर्थः, नाम सन्धिकार्यं न भवति, तस्य स्वकीयं यत् स्वरूपं, स्वकीयं यत् स्वाभाविकं रूपं तथैव तत्तिष्ठति इति अर्थः। प्रकृतिभावः इत्यस्य अयम् अर्थः इत्यर्थः। एवञ्च कथयति अग्रे व्याख्याता, एवञ्च पूर्वरूपम् अवादेशश्चन, नाम पूर्वरूपं यदि प्राप्तं भवति तदपि न भवति, अथवा एचो यवायावः इत्यनेन अवादेशः प्राप्यमाणः भवति तदपि न भवति। समीचीनं। गो अग्रम् इति प्रकृतिभावे रूपं मूले पश्यन्तु, रूपं दत्तं खलु, प्रथमं रूपम् अस्ति मूले गो अग्रम्, एवं खलु, नाम गोषु अग्रम्, एवं खलु, नाम गौः अथवा गवि अग्रम् इति वा तत्र विग्रहः भवितुम् अर्हति। नाम गौः या वर्तते अथवा यः वर्तते, गोशब्दः उभयलिङ्गि, तस्य अग्रभागः अत्र गो अग्रम् इति नाम्ना ज्ञातव्यं। समीचीनम्। अतः गो अग्रम् इत्यत्र तत्र पूर्वरूपं खलु प्राप्तं भवति, तन्न भवति, एवं खलु, तदिह न भवति। पाक्षिकः प्रकृतिभावः, नाम एकस्मिन् पक्षे प्रकृतिभावः भवति, सन्धिकार्यं न भवति। गो अग्रम् इत्येव उच्यते। विकल्पेन खलु अयं प्रकृतिभावः, तर्हि यस्मिन् पक्षे प्रकृतिभावः न भवति तत्र सन्धिकार्यं भवति। तत्र अग्रे कथयति व्याख्याता, पूर्वरूपे गोग्रं केन एङः पदान्तादति इति अस्ति एव खलु, सा व्यवस्था पक्षे प्रवर्तते एव, अतः गोग्रम् इति रूपं भवति। अग्रे कथयति, अत्र एङः इत्यपि अनुवर्तते इत्यतः अग्रे पठिष्यामः। अद्य तावत् अस्य सूत्रस्य उदाहरणद्वयमेव अस्माभिः अत्र दृष्टम्। समीचीनम्। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
एवञ्च अच्सन्धिप्रकरणस्य अस्य अयं तावत् 48 पाठः सम्पन्नतां गतः। अग्रिमे पाठे मिलामः पुनः। मङ्गलं जातं। नमः सर्वेभ्यः श्रोतृभ्यः।